महामन्त्रस्य अघोर ऋषिः अनुष्टुप्छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता नमः शिवायेति बीजम् शिवतरायेति शक्तिः महादेवायेति कीलकम् श्रीसाम्बदा शिवप्रसाद सिद्ध्यर्थे जपे विनियोगः अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः ओम दशपूर्णमासात्मने दक्षिणे अहमृते अमृतं ब्रह्मणि पञ्चन्यो मे मोद्रिष्वितः मोद्धा हृदये हृदयं मयि अहमये हृदयं मयि अहमृते अमृतं ब्रह्म नमो नमः सूदाय हन्त्याय वरानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्दिरे वाहिताय वक्षाणां पतये नमो नमो भुवन्तये वारिवस्विनाय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्नीनां पतये नमो नमः कृष्णभीताय धावते सत्त्वनां पतये